नमो नमः ज्योत्स्यन्याय चेन्द्ररूपिण्ये शुक्राय सततं नमः कल्याणे वृद्धां वृद्धे सिद्धे गुरवो नमो नमः गोवृद्धां लक्ष्मी सर्वाभीते नमो नमः दुर्गायै दुर्गभाराय साराय सर्वकारिण्ये यात्यो तदेव कृष्णाय धूम्राय सततं नमः हरि सौम्याधिरोत्राय नदा तस्यै नमो नमः नमो जगत्प्रतिष्ठाय देव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चैतन्यविधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मित्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः देवी सर्वभूतेषु कृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छान्दरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी